यतवाशेषणे अशवति यतवा प्रषणाशकनाधूपायामि देवायाजाने पृथिव्याः माखायतवा माखसि यतवाशेषणे माखायतवा माखसि यतवाशेषणे माखायतवा माखसि यतवाशेषणे माखायतवा माखसि यतवाशेषणे आराधिक्य प्रज्वाल्य रात्रिपार्थिवग्नो राजः पितुर्प्रायिणामभिः दिवः तदा कृषिवेहति प्रतिष्ठात आत्मेकं वर्तते तमः Om
त्वमेव त्वमेव शरणं मम देव देवा त्वमेव शरणं मम देव देवा त्वमेव शरणं मम देव देवा ॐ जलेन शीतले कर्णां पुष्पैः देव्याभिवन्दना आराधिक्यन वेदनाम् आराधिक्यग्रहणां मन्त्रपुष्पाञ्जलिः हरिः ॐ आदितनेनादितन्यामाय जन्ता देवस्तानि धर्म विप्रथमान्या सन्ना तेहानाकमहिमानः सचन्दादिपरामूर्वेदाद्याः सन्ति देवाः ॐ राजाधिराजाय विजयशालिने नमो वयं वै श्रवणाय कुर्महे समे कामानि कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ चक्षुरुतप्पिशमातो मोघं पिशमातो भूरुतप्पिशमातस्पाद सम्भाहुभियान्तामति सम्पादतरैर्यावा भूमि जानायन्ते व एकः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ भागीरथ्यै च विद्महे जन्मपुत्र्यै च धीमहि तन्नो गङ्गे प्रचोदयात् नानासुगन्धपुष्पाणि यथा नालोत्तमानि च पुष्पाञ्जलिर्मया दत्तो विहारा परमेश्वरी भगवती भागीरथ्यै गङ्गादेव्यै नमः मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि यानि कानि पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तो मदक्षिणापदे वदे नमः सर्वहितार्थायै जगदाधारहेतवे साष्टाङ्गोऽयं प्रणमस्मि प्रयत्नेन मया कृतः साष्टाङ्गनमस्कारान् समर्पयामि